श्रीः श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। दयाशतकम्। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। प्रपद्येतं गिरिं प्रायः श्रीनिवासानुकम्पया इक्षुस्सारस्रवन्त्येव यन्मूर्त्या शर्करायितं। प्रपद्येतं गिरिं प्रायः श्रीनिवासानुकम्पया इक्षुसारस्रवन्त्येव यन्मूर्त्या शर्करायितं। विगाहे तीर्थबहुलां शीतलां गुरुसन्ततिं श्रीनिवासदयां बोधि परिवाह परम्पराम्। कृतिनः कमलावासकारुण्यैकान्तिनो भजे दत्ते यत्सूक्तिरूपेण त्रिवेदी सर्वयोग्यताम्। पराशरमुखान् वन्दे भगीरथनये स्थितान् कमलाकान्तकारुण्यगङ्गाप्लावितमुद्वितान्। अशेषविघ्नशमनम् अनिकेश्वरमाश्रये श्रीमतः करुणाम्बोधौ शिक्षास्रोत इवोत्थितम्। समस्तजननीं वन्दे चैतन्यस्तन्यदायिनीं श्रेयसीं श्रीनिवासस्य करुणामिव रूपिणीं। वन्दे वृषगिरिशस्य महिषीं विश्वधारिणीं तत्कृपा प्रतिघातानां क्षमया वारणं यया। निशामयतु मां नीला यद्भोगपटलैर्ध्रुवं भावितं श्रीनिवासस्य भक्तदोषेष्वदर्शनम्। कमप्यनवधिं वन्दे करुणावरुणालयं वृषशैलतटस्थानां स्वयं व्यक्तिमुपागतम्। अकिञ्चननिधिं सूतिम् अपवर्गत्रिवर्गयोः अञ्जनाद्रीश्वरदयाम् अभिष्टौ मे निरञ्जनाम्। अनुचरशक्त्यादिगुणाम् अग्रेसरबोधविरचितालोकाम् स्वाधीनवृषगिरीशां स्वयं प्रभूतां प्रमाणयामि दयाम्। अभिनिखिललोकसुचरितमुष्टिं दयदुरितमूर्च्छनाजुष्टं सञ्जीवयतु दये माम् अञ्जनगिरिनाथरञ्जनी भवती। भगवति दये भवत्या वृषगिरिनाथे समाप्लुते तुङ्गे अप्रतिगमज्जनानां हस्तालम्बो मदागसामृग्यः। कृपणजनकल्पलतिकां कृतापराधस्य निष्क्रियामाध्यां वृषगिरिनाथदये त्वां विदन्ति संसारतारिणीं विबुधाः। वृषगिरिगृहमेदिगुणाः बोधबलैश्वर्यवीर्यशक्तिमुखाः दोषा भवेयुरेते यदि नामदये त्वया विना भूताः। आसृष्टिसन्ततानाम् अपराधानां निरोधिनीं जगतः पद्मा सहायकरुणे प्रतिसञ्चरकेलिमाचरसि। अचिदविशिष्टान् प्रलये जन्तूनवलोक्य जातनिर्वेदा करणकळेबरयोगं वितरसि वृषशैलनाथः करुणे त्वम्। अनुगुणदशार्पितेन श्रीधरकरुणे समाहितस्नेहा शमयसि तमप्रजानां शास्त्रमयेन स्थिरप्रदीपेन। रूढा वृषाचलपतेः पादे मुखकान्तिपत्रलज्जाया करुणे सुखयसि विनतान् कटाक्षविटपै करापचेयफलै। नयने वृषाचलेन्दोः तारामैत्रीं ददानया करुणे दृष्टस्त्वयैव जनिमान् अपवर्गमकृष्टपथ्यम् अनुभवति। समयोपनतैस्तव प्रवाहैः अनुकम्पे कृतः सम्प्लवादरित्री शरणागतसस्यमालिनीयं वृषशैले शकृषीवलं धिनोति। कलशोदधि सम्पदो भवत्याः करुणे सन्मतिमन्तसंस्कृतायाः अमृतां शमवैमि दिव्यदेहम् अमृतसञ्जीवन मञ्जनाचलेन्दोः।
जलधेरिव शीततादये त्वं वृषशैलाधिपते स्वभावभूता प्रलयारभटी नटीतदीक्षां प्रसवं ग्राहयसि प्रसक्तिलास्यम् प्रणतप्रतिकूलमूलघाती प्रतिकक्कोऽपि वृषाचलेश्वरस्य कलमेयवसापचायनीत्या करुणे किङ्करता तवोपयाति अबहिष्कृतनिग्रहान् विदन्तः कमलाकान्तगुणान् स्वतन्त्रादीन् अविकल्पमनुग्रहं दुहानां भवतीमेव दये भजन्ति सन्तः कमलनिलयस्त्वया दयालुः करुणे निष्करुणानिरूपणे त्वम् अत एव हितावकाश्रितानां दुरितानां भवति त्वदेव भीतिः अतिलङ्घितशासनेष्वभीक्ष्णं वृषशैलाधिपतिर्विजृम्भितोष्मा पुनरेव दये क्षमानिदानैः भवती माद्रियते भवत्यदीनैः करुणे दुरितेषु मामकेषु प्रतिकारान्तरदुर्जयेषु किन्नः कवचायितया त्वयैव शार्ङ्गी विजयस्थानमुपाश्रितो वृषाद्रिम् मयि तिष्ठति दुष्कृतां प्रधाने मितदोषानितरान् विचिन्वती त्वम् अपराधगणैरपूर्णकुक्षिः कमलाकान्तदये कथं भवित्री अहमस्म्यपराधचक्रवर्ती करुणे त्वं च गुणेषु सार्वभौमी विदुषी स्थितिमीदृशीं स्वयं मां वृषशैलेश्वरपादसात्कुरु त्वम् अहमस्म्यपराधचक्रवर्ती करुणे त्वं च गुणेषु सार्वभौमी विदुषी स्थितिमीदृशीं स्वयं मां वृषशैलेश्वरपादसात्कुरु त्वम् अशिथिलकरणेऽस्मिन्नक्षतश्वासवृत्तौ वपुषि गमनयोग्ये वासमासादयेयं वशगिरिकटकेषु व्यञ्जयस्तु प्रीतितैः मधुमथनदये त्वां वारिधाराविशेषैः अविदितनिजयोगक्षेममात्मानभिज्ञं गुणलवरहितं मां घोप्तु कामादये त्वं परवति चतुरैस्ते विभ्रमै श्रीनिवासे बहुमतिमनपायां विन्दसि श्रीधरण्योः फलवितरणतक्षं पक्षपातानभिज्ञं प्रगणुमनुविधेयं प्राप्य पद्मासहायं महति गुणसमाजे मानपूर्वं दये त्वं प्रतिवदसि यथार्हं पाप्मनां मामकानाम् अनुभवितुमगौगं नालमागामि कालः प्रशमयितुमशेषं निष्क्रियाभिर्न शक्यं स्वयमिति हि दये त्वं स्वीकृत श्रीनिवास शिथिलितभवभीति श्रेयसे जायसे नः अवतरणविशेषैरात्मलीलापदेशैः अवमतिमनुकम्पे मन्दचित्तेषु विन्दन् वृषभशिखरिनाथस्वन्निदेशेन नूनं भजति शरणभाजां भाविनो जन्मभेदान् परिहितमनुकम्पे भावयन्त्यां भवत्यां स्थिरमनुपदिहार्दं श्रीनिवासो ददानः ललितरुचिषु लक्ष्मीं भूमिनीलासु नूनं प्रतयति बहुमानं त्वत्प्रतिच्छन्दबुद्ध्या वृषगिरिसविदेषु व्याजतो वासभाजां दुरितकलुषितानां धूयमानादये त्वं करणविलयकाले कान्दिशीकस्मृतीनां स्मरयसि बहुलीलं माधवं सावधाना दिशि दिशि गतिविद्भिर्देशिकैर्नीयमाना स्थिरतरमनुकम्पे स्त्यानलग्ना गुणैस्त्वं परिगतवृषशैलं पारमारोपयन्ती भवजलधिगतानां पोतपात्री भवित्री परिमितफलसङ्गात् प्राणिनः किं पचानाः निगमविपणिमध्ये नित्यमुक्तानुशक्तं प्रसदनमनुकम्पे प्राप्तवत्या भवत्या वृषगिरिहरिनीलं व्यञ्जितं निर्विशन्ति
त्वयि बहुमतिहीनः श्रीनिवासानुकम्पे जगति गतिमिहान्यां देवि सम्मन्यते यः स खलु विबुधसिन्धौ सन्निकर्षे वहन्त्यां शमयति मृगतृष्णा वीचिकाभिपिपासाम् आज्ञां ख्यातिं धनमनुचरानादिराजादिकं वा काले दृष्टा कमलवसतेरप्यकिञ्चत्कराणि पद्माकान्तं प्रणिहितवतीं पालनेनन्यसाध्ये साराभिज्ञा जगति कृतिनः संश्रयन्ते दये त्वाम् प्राजापत्यप्रभृतिविभवं प्रेक्ष्य पर्याय दुःखं जन्माकाङ्क्षन् वृषगिरिवने जग्मुषां तस्तुषां वा आशासानाः कतिचन विभो त्वत्परिष्वङ्गधन्यैः अङ्गीकारं क्षणमपि दये हार्ददत्तुङ्गैरपाङ्गैः नाभीपद्मस्फुरणसुभगत्नव्यनीलेत्फलाभा क्रीडाशैलं कमपि करुणे वृण्वती वेङ्कटाख्यं शीता नित्यं प्रसदनवती श्रद्धदानावगाह्या दिव्या काचिज्जयति महती दीर्घिका तावकीना यस्मिन् दृष्टे तदितरसुखैर्गम्यते गोष्पदत्वं सत्यं ज्ञानं त्रिभिरवधिभिर्मुक्तमानन्दसिन्धुं त्वत्स्वीकारात् तमिह कृतिन सूरिबृन्दानुभाव्यं नित्यापूर्वं निधिमिव दये निर्विशन्त्यञ्जनाद्रौ सारं लब्ध्वा कमपि महतः श्रीनिवासाम्बुराशेः काले काले गणरसवती कालिकेवानुकम्पे व्यक्तोन्मेषमृगपतिगिरौ विश्वमाप्याययन्ती शीलोपज्ञं शरति भवती शीतलं सद्गुणौघम् भीमे नित्यं भवजलनिधौ मज्जतां मानवानाम् आलम्बार्तं वृषगिरिपतिस्त्वन्निदेशात् प्रयुङ्क्ते प्रज्ञासारं प्रकृतिमहता मूलभागेन जुष्टं शाखाभेदै सुभगमनगं शाश्वतं शास्त्रपाणिम् विद्वत्सेवा क्रतकनिकषैर्वीतपङ्काशयानां पद्माकान्तप्रणयति दये दर्पणं ते स्वशास्त्रं लीलादक्षां त्वदनवसरे लालयन् विप्रलिप्सां माया शास्त्रान्यपि दमयितुं त्वत्प्रपन्ना प्रतीपान् दैवात् प्राप्ते विषगिरितटं देहिनी त्वन्निदानात् स्वामिन् पाहीत्ववशवचने विन्दति स्वापमन्त्यं देवश्रीमान् दिशति करुणे दृष्टिमिच्छं स्त्वदीयाम् उद्गातेन श्रुतिपरिषदाम् उत्तरेणाभिमुख्यम् श्रेयस्सूतिं सकृदपि दये सम्मतां यः सखीं ते शीतोदारां लभतलनः श्रीनिवासस्य दृष्टिं देवादीनामयमनुनृतां देहवत्वेऽपि विन्दन् बन्धान्मुक्तो बलिभिरनगैः पूर्यते तत्प्रयुक्तैः दिव्यापाङ्गं दिशसि करुणे येषु सद्देशिकात्मा क्षिप्रं प्राप्ता वृषगिरिपतिं क्षत्रबन्ध्वादयस्थे विश्वाचार्या विधिशिवमुखाः स्वाधिकारोपरुद्धाः मन्ये माता जडयिव सुते वत्सला मादृशे त्वम् अतिकृपणोऽपि जन्तुरधिगम्य दये भवतीम् अशिथिलधर्मसेतुपदवीं रुचिरामचिरात् अमितमहोर्मिजालमतिलङ्घ्य भवाम्बुनिधिं भवति वृषाचले शपदपत्तननित्यदनी अभिमुखभावसम्पदभिसम्भविनां भविनां क्वचिदुपलक्षिता क्वचिदभङ्गुरगूढगती विमलरसवहा वृषगिरीशदये भवति सपदि सरस्वती वशमयत्यगमप्रतिगम् अपि करुणे जनस्य तरुणेन्दुविभूषणताम् अपि कमलासनत्वमपि धाम वृषाधिपते तरतमतावशेन तनुते ननुते वितति परहितवर्ष्मणा परिपचेलिमकेलिमती धृतभुवनादये त्रिविधगत्यनुकूलतरा वृषगिरिनाथपादपरिरम्भवति भवति अविदितवैभवापि सुरसिन्धुरिवातनुते सकृदवगाहमानमपतापमपापमपि
निगमसमाश्रिता निखिल लोकसमृद्धिकरी भजदगकूलमुत्र जगति परितप्तहिता प्रकटितहंसा मत्स्यकमाद्यवतारशता विबुधसरिच्छ्रियं वृषगिरीशदये वहसि जगति मितं पचा त्वदितरातुदये तरला फलनियमोञ्चिता भवति सन्तपनाय पुनः त्वमिह निरङ्कुशप्रशकनादिविभूतिमती वितरसि देहिना निरवधिं वृषशैलनिधिम् सकरुणलौकिकप्रभुपरिग्रहनिग्रहयोः नियतिमुपाधिचक्रपरिवृत्तिपरम्परया वृषभमहीधरेश करुणे वितरङ्गयतां श्रुतिमितसम्पदि त्वयि कथं भविता विषयः वृषगिरिकृष्णमेघजनितां जनितापहरां त्वदभिमतिं सुवृष्टिमुपजीव्य निवृत्ततृषः बहुषु जलाशयेषु बहुमानमपोह्य दये न जहति सत्पथं जगति चातकवत्कृतिनः त्वदुदयतूलिकाभिरमुना वृषशैलजुषा स्थिरचलशिल्पनैव परिकल्पितचित्रधियः यतिपतियामुनप्रभृतयः प्रतयन्ति दये जगति हितं न ननस्त्वयि भरन्यसनाद्यधिकम् मृदुहृदये दये मृदितकामहिते महिते धृतविबुधे वृदेषु विततात्मधुरे मधुरे वृषगिरिसार्वभौमदयिते महिते महितीं भावुकनिधे निदेहि भवमूलहरा लहरीम् अकूरपारैरेकोदकसमयवैतण्डितकजवैः अनिर्वाप्यां क्षिप्रं क्षपयितुम् अविद्याख्यबडबां कृपे त्वं तत्तादृक्प्रतिमवृषपृथ्वीधरपति स्वरूपद्वैगुण्यद्विगुणनिजबिन्दुप्रभवसि विवित्सावेताळी विगमपरिशुद्धेऽपि हृदये पटुप्रत्याहारप्रभृतिपटपाक् प्रचिकिताः नमन्तस्त्वां नारायणशिखरिकूटस्थकरुणे निरुद्धत्वद्रोहा नृपतिसुतनीतिं न जगति अनन्याधीनः सन्भवति परतन्त्रप्रणमतां कृपे सर्वतृष्ठ न गणयति तेषामप्रकृतिं पतिस्त्वत्पारार्थ्यं प्रतयति वृक्ष्माधरपति व्यवस्थां वैयात्यादिति विघटयन्ति विहरसि अपां फत्युशत्रूनसहनमुनेर्धर्मनिगलं कृपे काकायस्यैकं हितमिति हिनस्तिस्मनयनम् विलीनस्वातन्त्र्यो वृषगिरिपतिस्त्वद्विकृतिभिः दिशत्येवं देवो जनितु सगतिं दण्डनगतिम् निषादानां नेता कापि कुलपति कापि शबरी कुचेलकुब्जा व्रजयुवतयो माल्यकृतिति अमीषां निम्नत्वं वृषगिरिपते उन्नतिमपि प्रभूतैस्त्रोताभिः प्रसभमनुकम्पे समयसि त्वया दृष्टस्तुष्टिं भजति परमेष्टिनि जपदे वहन्मूर्तिरष्टौ विहरति मृडानि परिमृडः बिभर्ति स्वाराज्यं वृषशिखरी शृङ्गारि करुणे शुनासीरो देवासुरसमरनासीरः सुभटः दये दुग्धो दन्वद्व्यतियुतसुधा सिन्धुनयतः त्वदाश्लेषन् नित्यं जनितमृतसञ्जीवनदशा स्वदन्ते दान्तेभ्यः श्रुतिवदनकर्पूरगुलिकाः विशुन्वन्तश्चित्तं वृषशिखरि विश्वम्भरं गुणाः जगज्जन्मस्थेम प्रलयरचना केलिरसिकः विमुक्त्येकद्वारं विघटितकवाटं प्रणयिनाम् इति त्वय्यायतं द्वितयमुपदीकृत्य करुणे विशुद्धानां वाचां वृषशिखरिनाथ स्तुतिपदम् कलिक्षोभोन्मीलिक्षिति कलुषकूलङ्कषजवैः अनुच्छेदैरेतैरवठथटवैषम्यरहितैः प्रवाहैस्ते पद्मा सहचरपरिष्कारिणी कृपे विकल्पन्ते नल्पा वृषशिखरिणो निर्जरगणः खिलं चेतो वृत्ते किमिदमिति विस्मेरभुवनम्
कृपे सिंहक्ष्मा भृतकृतमुखचमत्कारकरणं भरण्यासच्छन्न प्रबलवृजिन प्राभृतभृतां प्रतिप्रस्थानं ते श्रुतिनगर शृङ्गाटकजुषः त्रिविधचिदचित्सत्तास्थेम प्रवृत्तिनियामिका वृषगिरिविभोरिच्छा सा त्वं परैरपराहता कृपणभरभृत्किं कुर्वाण प्रभूतगुणान्तरा वहसि करुणे वैचक्ष्ण्यं मदीक्ष्यणसाहसे वृषगिरिपतेर्हृद्या विश्वावतार सहायिनी क्षपितनिखिलावद्या देवी क्षमादिनिषेविता भुवनजननी पुंसां भोगापवर्गविदायिनी पितमसि पदे व्यक्तिं नित्यां बिभर्षिदये स्वयमुदयिन सिद्धाद्या विष्कृताश्च शुभालयाः विविधविभवव्यूहावासा परं च पदं विभोः वृषगिरिमुखेष्वेतेष्विच्चा वदि प्रतिलब्धये दृढविनिहिता निःश्रेणिस्त्वं दये निजपर्वभिः हितमिति जगद्दृष्ट्या क्लिप्तैरक्लिप्तफलान्तरैः अमितिविहितैरन्यैर्धर्मायितैश्च यदृच्छया परिणतबहुच्छद्मा पद्मा सहायदये स्वयं प्रदिशसि निजाभिप्रेतं न प्रशाम्यत्पत्रपा अतिविधिशिवैरैश्वर्यात्मानुभूतिरसैर्जनान् अहृदयमिहोपच्छन्दैषाम असङ्गदर्शार्तिनी तृषितजनतातीर्थस्नानक्रमक्षपितैनसां वितरसि दये वीतातङ्का वृषाद्रिपते पदम् वृषगिरिसुधासिन्धौ जन्तुर्दये निहितस्त्वया भवभयपरितापचित्यै भजन्नघर्मर्षणं मुषितकलुषो मुक्तेरग्रेसरैरभिपूर्यते स्वयमुपनतैः स्वात्मानन्दप्रभृत्यनुबन्धिभिः अनितरजुषामन्तर्मूलेऽप्यपायपरिप्लवे कृतविदनगा विविच्चैद्यैषां कृपेयमवश्यतां प्रपदनफलप्रत्यादेश प्रसङ्गविवर्जितं प्रतिविधिमुपाधस्थे सार्धं वृषाद्रिहितैषिणा क्षणविलयिनां शास्त्रार्थानां फलाय निवेशिते सुरपितृगुणे निर्वेशात् प्रागपि प्रलयं गते अधिगतवृषक्ष्मा भृन्नाथाम् अकालवशं वदां प्रतिभुवमिह व्याचाक्युस्त्वां कृपे निरुपप्लवाम् त्वदुपसदनादध्यश्वो वा महाप्रलयेऽपि वा वितरति निजं पादाम्भोजं वृषाचलशेखरः तदिह करुणे तत्तत्क्रीडा तरङ्गपरम्परा तरतमथया जुष्टायास्ते दुरत्ययथां विदुः प्रणिहितधियां त्वत्सम्पृक्ते वृषाद्रिशिखामणौ प्रसृमरसुधाधाराकारा प्रसीदति भावना दृढमिति दये दत्तास्वादं विमुक्तिवलाहकं निभृतगरुतो निध्यायन्ति स्थिराशय चातकाः कृपे विगतवेलया कृतसमग्रपौषेस्त्वया कलिज्वलनदुर्गते जगति कालमेघायितं वृषक्षितिधरादिषु स्थितिपदेषु सानुप्लवैः वृषाद्रिपतिविग्रहैर्व्यपगता किलावग्रहैः प्रसूय विविधं जगत्तदभिवृद्धये त्वं दये समीक्षणविचिन्तनं प्रभृतिभिः स्वयं तादृशैः विचित्रगुणचित्रतां विविधदोषवैदेशिकीं वृषाचलपते स्तनुं विशसि मत्स्यकूर्मादिकाम् युगान्तसमयोचितं भजति योगनिद्रारसं वृषक्षृतिभृदीश्वरे विहरणक्रमाजाग्रती उदीर्णचतुरार्णवी कदनवेदिनी मेदिनी समुद्धतवती दये तदभिजुष्टया दंष्ट्रया
सटापटलभीषणे सरबसाट्टहासोद्भटे स्फुरत्कृति परिस्फुटद्भ्रुकुटिके पिवक्त्रोकृते दये वृषगिरीशितुर्दनुज डिम्बदत्तस्थना सरोजसदृशा दृशा समुदिताकृतिर्दृश्यसे प्रसक्तमधुना विधिप्रणिहितैः सपर्योदकैः समस्तदुरितच्छिदा निगमगन्धिना त्वं दये अशेषमविशेषतस्त्रिजगदजनाध्वीषितुः चराचरमचीकरश्चरणपङ्कजेनाङ्कितम् परश्वततपोधनप्रतनसत्क्रतूपाकृत क्षितीश्वरपशुक्षरच्छतज कुङ्कुमस्थासकैः वृषाचलदयाळुना ननु विहर्तुमालिप्यताः निधाय हृदये दये निहतरक्षितानां हितम् कृपे कृतजगद्दिते कृपणजन्तुचिन्तामणे रमासहचरं तदा रघुदुरीण्यतन्त्या त्वया व्यभज्यत सरित्पति सकृदवेक्षणात् तत्क्षणात् प्रकृष्टबहुपातकप्रशमहेतुना सेतुना कृपे परवतस्त्वया वृषगिरीशितु क्रीडितम् जगत्तिदमशेषतस्तदिदमित्थमर्थ्याप्यते मदच्चलपरिच्युतप्रणतदुष्कृतप्रेक्षितैः हतप्रबलदानवैर्हलधरस्य हैलाशतैः प्रभूतविबुधाद्विषद्भरणखिन्न विश्वम्बरा भरापनयनश्चला त्वमवतार्य लक्ष्मीधरम् निराकृतवती दये निगमसौददीपश्रिया विपश्चिदविगीतया जगति गीतयान्दं तमः वृषादिहयसादिनप्रबलधोर्मरुत्प्रेङ्कितः त्विषा स्फुटतटिङ्गणस्त्वसेक संस्कारवान् करिष्यति दये कलिप्रबलगर्मनिर्मूलनः पुनः कृतयुगाङ्कुरभुवि कृपाणधाराधरः विश्वोपकारमिति नाम सदा दुहानाम् अद्यापि देवि भवतीमवधीरयन्तं नाथे निवेशय वृषाद्रिपतेर्दये त्वं न्यस्तस्वरक्षणबरं त्वयि मां त्वयैव नैसर्गिकेण तरसा करुणे नियुक्ता निम्नेतरेऽपि मयि ते विततिर्यदि स्यात् विस्मापयेदृशगिरीश्वरमप्यवार्या वेलातिलङ्कनदशेव महाम्बुराशेः विज्ञातशासनगतिर्विपरीतवृत्त्या वृत्रादिभिः परिचितां पदवीं भजामि एवं विधे वृषगिरीशदये मयि त्वं दीने विभो शमय दण्डधरत्वलीलाम् मा साहसोक्तिगणकञ्चुकवञ्चितान्यः पश्यत्सु तेषु विददां यति साहसानि पद्मासहाय करुणेन रुरत्सि किं त्वं घोरं कुलिङ्गशकुनेरिव चेष्टितं मे विक्षेपमर्हसि दये विपलायितेऽपि व्याजं विभाव्य वृषशैलपतेर्विहारं स्वाधीनसत्त्वसरिणः स्वयमत्र जन्तौ द्रागीयसि दृढतरा गुणवागुरा त्वम् सन्तन्यमानमपराधगणं विचिन्त्य त्रस्यामि हन्त भवतीं च विभावयामि अह्नाय मे वृषगिरीशदये जगीमाम् आशीविषग्रहणकेलिः निभामवस्थाम् औत्सुक्यपूर्वमुपकृत्य महापराधान् मातः प्रसादयितुमिच्छति मे मनस्त्वाम् आलिह्यतान् निरवशेषमलब्धतृप्तिः तास्यस्य हो वृषगिरीशधृतादये त्वम् जह्यात् वृषाचलपति प्रतिगेऽपि न त्वां घर्मोपतप्त इव शीतलतामुदन्वान् सा मामरुन्तुदवरण्यसनानुवृत्तिः तद्वीक्षणैः स्पृशदये तव केलिपद्मैः दृष्टेऽपि दुर्बलधियं दमनेऽपि दृप्तं स्नात्वापि धूलिरसिकं भजनेऽपि भीमं भद्वा गृहाण वृषशैलपतेर्दये मां त्वद्वारणं स्वयमनुग्रहशृङ्खलाभिः नाथः परं किमपि मे त्वयि नाथनीयं मातर्दये मयि कुरुष्व तथा प्रसादं बद्धादरो वृषगिरी प्रणयीततासौ मुक्तानुभूतिमिह दास्यति मे मुकुन्दः
निस्सीमवैभवजुषां मिषतां गुणानां स्तोतुर्दये वृषगिरीशगुणेश्वरीं त्वां तैरेव नूनमवशैरभिनन्दितं मे सत्यापितं तव बलादकुतो भयत्वम् अद्यापि तद्वृषगिरीशदये भवत्याम् आरम्भमात्रमनिदं प्रथमस्तुतीनां सन्दर्शितस्वपरनिर्वहणसहेताः मन्दस्य साहसमिदं त्वयि वन्दिनो मे प्रायोदये त्वदनुभावमहाम्बुराशौ प्राचेतस प्रभृतयोऽपि परं तटस्थाः तत्रावतीर्णमतलस्पृशमाप्लुतं मां पद्मापते प्रहसनोचितमाद्रियेताः वेदान्तदेशिकपदे विनिवेश्य बालं देवोदयाशतकमेतदवादयन् मां वैहारिकेण विधिना समये गृहीतं वीणाविशेषमिव वेङ्कटशैलनाथः अनवधिमधिकृत्य श्रीनिवासानुकम्पाम् अविततविषयत्वात् विश्वमव्रीडयन्ती विविधकुशलनीवी वेङ्कटेशप्रसूता स्तुतिरियमनवद्या शोभते सत्त्वबाजाम् शतकमिदमुदारं सम्यगं यस्य मानान् वृषगिरिमधिरुह्य व्यक्तमालोकयन्ती अनितरशरणानामादिराज्येऽभिषिञ्चेत् शमितविमतपक्षा शार्ङ्गदन्वानुकम्पा विश्वानुग्रहमातारं व्यतिषजतः स्वर्गापवर्गां सुधा सत्रीचिमिति वेङ्कटेश्वरकविर्भक्त्या दयामस्तुत पद्यानामिह यद्विदेय भगवत्सङ्कल्प कल्पद्रुमात् जञ्जामारुत धूतचूतनयत साम्पातिकोऽयं क्रमः विश्वानुग्रहमातरं व्यतिषदः स्वर्गापवर्गां सुधा सद्रीचिमिति वेङ्कटेश्वरकविर्भक्त्या दयामस्तुत पद्यानामिह यद्विदेय भगवत्सङ्कल्पकल्पद्रुमात् जञ्जामारुतधूतचूतनयत साम्पातिकोऽयं क्रमः कामं सन्तुमितः करम्बितकृणा वद्यामि पद्यामिनः कस्यास्मिन् शतके सदम्बुकतके दोषश्रुतिं क्षाम्यति निष्प्रत्यूह वृषाद्रिनिर्जरजरत्कारच्चलेनो चलन् दीनालम्बन दिव्यदम्पतिदया कल्लोलकोलाहलः कामं सन्तुमितः करम्बितगुणः पद्यानि पद्यानिनः कस्यास्मिन् शतके सदम्बुकतके दोषश्रुतिं क्षाम्यति निष्प्रत्यूह वृषाद्रिनिर्जरजरत्कारच्चलेनो चलन् दीनालम्बन दिव्यदम्पतिदया कल्लोलकोलाहलः कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः इति दयाशतकम्।